शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। चूडामणिकृतविधिर्वलयीकृतवासुकिः भवो भवतु भव्याय लीलाताण्डवपण्डितः। लक्ष्मीपादयुगं प्रणम्य पितरं श्रीबालकृष्णाभिधम् भारद्वाजकुलाम्बुधौ विधुमिव श्रीगौरवस्याम्बुजात् ज्ञात्वा शेषमतं मितेन वचसा सिद्धान्तमुक्तावली गूढार्थान् स्तनुते यथामति महादेवः परेषां कृतिः इति महादेवः इति ग्रन्थकर्तुः नाम इति अवगम्यते। तर्हि शब्दखण्डप्रभृति आदौ पठामः। प्रत्यक्षखण्डमारभ्य आगम्यते चेत् कदाचित् तद् बृहदस्ति इति कृत्वा अत्र जामिता जायते, अतः शब्दखण्डं पठित्वा एवं रूपेण गच्छामः। पदज्ञानं तु करणं द्वारं तत्र पदार्थधीः शाब्दबोधः फलं तत्र शक्तिधीः सहकारिणी। उपजीव्योपजीवकभावकसङ्गतिमा अभिप्रेत्याः मूले पदज्ञानं त्वयि। नाम उपमानं निरूप्य किमर्थं शब्दस्य निरूपणं क्रियते। यथा वा अन्यत्रापि इदानीं प्रत्यक्षनिरूपणानन्तरं किमर्थम् अनुमानं निरूप्यते इति चेत् तत्रापि उपजीव्योपजीवकभावः सङ्गतिः। नाम प्रत्यक्षमुपजीव्य अनुमानं भवति। नाम हेतुदर्शनं प्रत्यक्षात्मकं भवति साधारणतः इत्यतः तत् उपजीव्यम् इदम् उपजीवकम्। अत्र वस्तुगत्या प्रयोजकं यद्भवति तदुपजीव्यं भवति, यत् प्रयोजकं तदुपजीवकं भवति। क इति आगच्छति चेत् अस्माकं कथं भवति इत्युक्तौ प्रयोजकं कारणम् एतादृशेषु भवति, किन्तु अत्र वैपरीत्यं भवति। उपजीव्यं नाम किं प्रयोजकं तदुपजीव्यं नाम किम् उपजीव्य किं भवति। उपजीव्य नाम किम् अपेक्ष्य इत्यभिप्रायः। कारणम् इति प्रयोजकम् इति। तथा च प्रकृते कथम् उपजीव्योपजीवक उपमानस्य शब्दस्य च इति चेत् तत्र अतिदेशवाक्यार्थस्मरणं व्यापारः इति उच्यते। गवयदर्शनेन अतिदेशवाक्यार्थस्मरणं व्यापारः। तर्हि तत्र अतिदेशवाक्यार्थस्मरणं यदस्ति तद् शाब्दबोधात्मकम् इति प्राचीनम्। नाम उपमानं नाम किम् इति चेत् अतिदेशवाक्यजन्य शाब्दबोधः इति उच्यते, अथवा वाक्यार्थजन्य शाब्दबोधः इत्यपि तदेव उपमानम् इति उच्यते। तर्हि अन्त्यतो गत्वा तत्र शाब्दबोधः क्वचित् अपेक्षते। अतः तदुपजीव्यैव इदं भवति। तथा च किं जातम् उपमानम् इदानीं शाब्दबोधं प्रति किं तत्र गमकं भवति इति अभिप्रायः इति उच्यते। एवकारार्थकस्य मूलस्थ तुशब्दस्य व्यवच्छेद्यं स्पष्टयति। कदाचित् मया ह्यः वा परह्यः वा आसीत् तु नु एतेषां कुत्र इति चेत् क्वचित् स्थलेषु तु इत्यस्य व्यवच्छेदः नाम निरासः क्रियते किञ्चित् एवं रीत्या अस्ति। अत्र आगतं पदज्ञानं तु करणम् इत्युक्तं खलु। पदज्ञानं तु करणम् इति तुकारे तु इति शब्देन कारिकावल्यां किमभिप्रेतम् इति मुक्तावल्याम् उच्यते। किं न तु ज्ञायमानं पदं करणं, न तु ज्ञायमानं मुक्तावल्यां तदेव किम् एवकारार्थकस्य मूलस्थ तुशब्दस्य। तर्हि एवकारार्थकं किं भवति तुशब्दः। नाम तु इत्यस्य कः अर्थः एव इत्यर्थः। पदज्ञानं तु करणम् इत्यस्य अर्थः कः पदज्ञानमेव करणम्, अन्यत् न। किम् अन्यत् भवितुमर्हति ज्ञायमानं पदं भवितुमर्हति। किमन्यत् भवितुमर्हति ज्ञायमानं पदं भवितुमर्हति। तदुच्यते एवकारार्थकस्य किं मूलस्थ तुशब्दस्य व्यवच्छेद्यं स्पष्टयति। एवकारः नाम किम् अन्यव्यवच्छेदः, इतरव्यवच्छेदार्थकः भवति। तर्हि इतरत् किं तत्र व्यवच्छेद्यते ज्ञायमानं पदं व्यवच्छेद्यते। मौनिश्लोकादावित्यादिना द्वित्वादिबोधक विजातीय हस्तचेष्टादेः संग्रहः। मौनिश्लोकादौ शाब्दबोधात् पदाभावेपि ज्ञायमानं पदं न तु ज्ञायमानं पदं करणं। किमर्थं पदाभावेपि मौनिश्लोकादौ शाब्दबोधात्। तत्र मौनिश्लोकः एकः उक्तः। आदिशब्देन किं स्वीक्रियते इदं
बहुत्र अत्र आगच्छति आदिशब्देन मूले आदिशब्दः उक्तः खलु आदिशब्देन किम् आगच्छति मौनिश्लोकादावित्यादिना इत्यादिना मौनिश्लोकादौ इत्यत्र आदिना किं स्वीक्रियते द्वित्वबोधक विजातीय हस्तचेष्टादेः संग्रहः एवमुच्यते चेष्टा किम् अत्र किमपि शब्दः प्रयोगः न क्रियते किन्तु शाब्दबोधस्तु भवति एवमुच्यते चेत् द्वित्वशब्दस्य स्मरणं भवति तदुत्तरं पदार्थस्मरणं तदुत्तरं शाब्दबोधः अन्यथा पदार्थज्ञानमात्रस्य व्यापारत्वे अन्यथा इति कुत्र अस्ति अन्यथा पदज्ञानवतः प्रत्यक्षादिना पदार्थोपस्थितावपि शाब्दबोधापत्तेः नाम पदजन्यपदार्थस्मरणं व्यापारः इति किमर्थम् पदार्थस्मरणमात्रं व्यापारः कुतो न तदेव उच्यते अन्यथा इति शब्दस्य अर्थः कः पदार्थज्ञानमात्रस्य नाम पदार्थज्ञानमेव यदि व्यापारः इति उच्यते तदा किं भवति तत्रैव उक्तम् अन्यथा पदज्ञानवतः प्रत्यक्षादिना पदार्थोपस्थितावपि शाब्दबोधापत्तेः प्रत्यक्षादिना पदार्थोपस्थितिः न तु शब्दज्ञानेन पदार्थोपस्थितिः किन्तु प्रत्यक्षेण यत्र पदार्थोपस्थितिः ततः यद् ज्ञानम् उत्पद्यते तदसोऽपि शाब्दबोधः एव स्यात् तत्रापि पदजन्यपदार्थोपस्थितावपि घटकत्वं सप्तम्यर्थः तत्रापि नाम पदजन्य पदार्थस्मरणं व्यापारः इत्यत्र तत्र इत्यस्ति खलु तत्र त्रल् प्रत्ययः अस्ति तच्छब्दः तदुत्तरं त्रल् प्रत्ययस्य घटकत्वम् अर्थः तर्हि तच्छब्दः पूर्वपरामर्शकः पूर्वं किं परामर्श्यते पूर्वस्थं किं पदार्थस्मरणं पदज्ञानजन्य इत्यभिप्रायः तत्र तर्हि तत्रापि पदजन्यपदार्थोपस्थितावपि इत्यर्थः तत्रापि इत्यस्य किमर्थः पदजन्यपदार्थोपस्थितावपि वृत्त्यापदजन्यत्वं बोध्यं नाम वृत्त्यापदजन्यपदार्थोपस्थितौ स्थितिः व्यापारः इति तर्हि घटकत्वं सप्तम्यर्थः सप्तमी कुत्र अस्ति त्रल् प्रत्ययः सप्तम्यर्थे त्रल् सप्तम्यास्तल् इति सूत्रं प्रायः पञ्चम्यास्तसिल् ततः इत्यागच्छति खलु तसिल् प्रत्ययान्तम् अपरत्र त्रल् प्रत्ययान्तं भवति तत्रापि पदजन्य पदार्थोपस्थितावपि घटकत्वं सप्तम्यर्थः अन्यथा वृत्त्येत्यस्य अनुपादाने अन्यथा इत्यस्य उपरि पुनः अन्यथा घटादिपदात् समवाय संबंधेन आकाशस्मरणे जाते आकाशस्यापि शाब्दबोधापत्तेः पदस्य आकाशेन सह कः संबन्धः समवायः पदार्थेन सह वृत्तिलक्षणान्यतरः सम्बन्धः भवति अतः तदपि वृत्त्या इति किमर्थम् अन्यथा यदि वृत्त्येत्यस्य अनुपादाने इत्यर्थः ननु वृत्तिर्यदि शक्तिः तदा गंगापदात् तीरबोधो न स्यात् तत्र शक्तिया पदजन्यतीरोपस्थितेरभावात् अतः तर्हि वृत्तिर्नाम साधारणतया शक्तिरिति स्वीक्रियते खलु तर्हि शक्तिरिति स्वीक्रियते चेत् गंगापदात् शक्तिया तीरबोधोपस्थितिर्न स्यात् इति चेत् अत एव उच्यते वृत्तिश्च अत्र सर्वत्र पश्यतु मूलोक्तस्य अभिप्रायः अत्र कथं स्पष्टम् अत्र उपपाद्यते वृत्तिश्च शक्तिलक्षणान्यतरसम्बन्धः वृत्तिश्चेति अत्र पश्यतु अन्यतरसम्बन्धः किं शक्तिलक्षण अन्यतरसम्बन्धः किमर्थं तत्र समासानां ज्ञानम् अपेक्षते इदानीं शक्तिलक्षण अन्यतरसम्बन्धः अत्र विग्रहवाक्यं कथमुच्यते लक्षणे शक्तिश्च लक्षणा च शक्तिलक्षणे शक्तिलक्षणयोः अन्यतर शक्तिलक्षणान्यतर शक्तिलक्षणान्यतरश्च संबन्धश्च अन्यतरस्य सम्बन्धः इत्यपि भवितुम् अर्हति वा अन्यतरस्य तदपि तर्हि कः अर्थः प्रकृते तर्हि किमागतं शक्तिलक्षणयोः यः सम्बन्धः शक्तिलक्षणान्यतरसम्बन्धः शक्तिलक्षणयोर्मध्ये एकस्य सम्बन्धः शक्तिलक्षणान्यतरसम्बन्धः इत्यपि वक्तुं शक्यते शक्तिलक्षणयोः मध्ये एकः यः सम्बन्धः इत्यपि वक्तुं शक्यते नाम समासद्वयं किं किं भवितुम् अर्हति अत्र षष्ठी तत्पुरुषः कर्मधारयः अत एव उच्यते अतः प्रकृत व्याख्यानं तत्र क्रियते अन्यतरसम्बन्धः नाम किम् अन्यतरात्मकः सम्बन्धः
अन्यतरात्मकः सम्बन्धः नाम किं? तथा तथा तर्हि कः समासः उक्तः? अन्यतरात्मकः सम्बन्धः नाम कर्मधारय। अन्यतरात्मकः अन्यतररूपः इत्यर्थः। अन्यतरश्चासौ सम्बन्धः। अतः समासानां ग्रहणं तस्य अन्यथा नैव ज्ञायते। अत्र किमर्थं व्याख्यानम् उच्यते? यदि तत्र किमपि शङ्का भवितुम् अर्हति चेदेव व्याख्यायते खलु। अन्यथा तूष्णीम् एतेषां व्याख्यानं कर्तुम् इदं नास्ति, अवसरः न भवति। तर्हि जातम्। अत्रैव शक्तिज्ञानस्योपयोगः। अत्रैव नाम कुत्र? पदजन्यपदार्थोपस्थितावेव शक्तिज्ञानस्योपयोगः। उपयोगः नाम किं? तत्र सह कार्यकारणत्वं। सा चेति, सा च नाम इच्छा, वृत्तिश्च किमस्ति तत्र? सा च अस्मच्छब्दाद् अयमर्थः अत्र अग्रे अस्ति। सम्बन्धः स च अस्मच्छब्दाद् इत्यस्ति। ईश्वरेच्छा खलु? न सा च इति कुत्र अस्ति? सा च शक्तिश्च पदेन सह पदार्थस्य सम्बन्धः। सा च अस्मात् शब्दात् अयमर्थो बोद्धव्यः इति ईश्वरेच्छारूपः। अत्र स च इत्यस्ति। भवतु, सा च इत्येव अस्ति। यतः अनेन ज्ञायते खलु। सा च इति उक्तं खलु। तर्हि इदानीम् अत्र आशंका किं भवति? यद्यपि ईश्वरेच्छायाः ऐक्यात्, यतः ईश्वरेच्छा नानाविधा न भवति, अस्माकम् इच्छा यथा तथा न भवति। सर्वविषयिणी ईश्वरस्य इच्छा भवति, सर्वविषयकम् ईश्वरस्य ज्ञानं भवति। तर्हि यद्यपि ईश्वरेच्छायाः ऐक्यात्, नाम इच्छा व्यक्तिः एका एव ईश्वरस्य, अस्माकम् इच्छाः यथा वा नाना भवन्ति तद्वद् ईश्वरस्य न भवन्ति। ईश्वरः एकः, ईश्वरस्य इच्छापि एका एव। ऐक्यात् घटपतात् घटो बोद्धव्यः इति ईश्वरेच्छा पटेप्यस्ति। कुतः? ईश्वरेच्छायां पटोपि विषयः। अतः घटपदजन्यबोधविषयत्वनिष्ठप्रकारतानिरूपकेश्वरेच्छा विशेष्यत्वं पटेप्यस्ति। एवं गङ्गापदजन्यबोधविषयत्वप्रकारकेच्छायाः तीरेऽपि सत्त्वात् तदपि अस्ति। तीरमपि ईश्वरेच्छायां विषयः। तर्हि तीरमपि शक्ति एव बोधयितुं शक्यते इति एकः क्लेशः। एकत्र तु घटपदात् पटस्य उपस्थितिः स्यात्, अपरत्र शक्ति एव गङ्गापदात् तीरस्य बोधः स्यात्। शक्ति एव तीरबोधोपपत्तेः लक्षणोच्छेदापत्तिः इति दोषाः सन्ति। दोषद्वयम्। उच्छेदः नाम लक्षणस्य किं निरासापत्तिः। लक्षणमात्रं न स्यात्। किमर्थं? सर्वत्र शक्ति एव उपपत्तौ लक्षणाकल्पनायां किं मानम्? उच्छेदः नाम तदेव निरासनम् इत्यभिप्रायः। इति यद्यपि नाम यद्यपि इत्यनेन उक्तं चेत् इदं द्वयम् आशङ्का। यदि ईश्वरेच्छाशक्तिरित्युच्यते तर्हि आशङ्काद्वयं। घटपदस्य शक्तिः पटे स्यात्, शक्त्यैव गङ्गापदात् तीरबोधोपस्थित्या। तीरबोधोऽस्ति भवतु इति चेत् लक्षणामात्रोच्छेदप्रसङ्गः, लक्षणैव न स्यात्। तथापि गङ्गापदवाच्यत्वव्यवहारस्य तीरे अभावात्, गङ्गापदवाच्यत्वव्यवहारः तु तीरे नास्ति। वाच्यत्वं नाम किं? शक्त्या बोध्यत्वं, पदबोध्यत्वं। नाम शक्तिः, शक्यत्वं, गङ्गापदशक्यत्वं, गङ्गापदवाच्यत्वं नाम तादृशस्य व्यवहारस्य तीरे अभावात् गङ्गादिपदजन्यबोधविषयतात्वावच्छिन्न प्रकारतानिरूपितविशेष्यता सम्बन्धेन ईश्वरेच्छैव गङ्गादिपदानां शक्तिः। अत्र किं कृतं? पदजन्यबोधविषयत्वनिष्ठप्रकारता इत्युच्यते खलु। तादृशी प्रकारता केन रूपेण? किं विषयतात्वेन रूपेण वा गङ्गापदजन्यबोधनिरूपित प्रकारतात्वेन वा? प्रकारतात्व विषयतात्वावच्छिन्न इत्यस्ति वा? बोधविषयतात्वेन वा शुद्धविषयतात्वेन वा? किमपि नास्ति। इदानीं कथमस्ति? पदजन्यबोधविषयत्वनिष्ठप्रकारतानिरूपिता ईश्वरेच्छीया विशेष्यता यत्र वर्तते तत्र शक्तिः इति उच्यते। इदानीम् इयं या पदजन्यबोधविषयत्वनिष्ठा प्रकारता सा किं विषयतात्वावच्छिन्ना वा उत गङ्गापदजन्यबोधविषयतात् तत्तत्पदजन्यबोधविषयतात्वावच्छिन्ना वा? यदि शुद्धविषयतात्वावच्छिन्ना चेत् प्रकारता, तर्हि तद् यत्र क्वापि भवितुम् अर्हति। किन्तु
इदं पदजन्यबोधविषयतात्वावच्छिन्नत्वं यदा निवेश्यते तर्हि तत् तत्र न सम्भवति इत्यभिप्रायः। तदेव उच्यते। तीरादिनिष्ठविशेष्यतायाः गङ्गादिपदजन्यबोधविषयत्वप्रकारता निरूपितत्वेपि तदेव उच्यते। पश्यतु, गङ्गादिपदजन्यबोधविषयत्वनिष्ठप्रकारता निरूपितत्वं ईश्वरेच्छा निरूपितत्वं विशेष्यत्वं यद्यपि तीरादिनिष्ठविशेष्यतायाम् अस्ति, इच्छीय इति वक्तव्यम्। अवगतं वा? तीरादौ विशेष्यता, पदार्थे विशेष्यता भवति, ईश्वरेच्छायां पदार्थे विशेष्यता। तत्र किं प्रकारतया भाति? पदजन्यबोधविषयत्वं प्रकारतया भाति। तर्हि गङ्गापदजन्यबोधविषयत्वनिष्ठप्रकारता निरूपिता विशेष्यता ईश्वरेच्छीया विशेष्यता तीरे अस्ति, यतः ईश्वरेच्छायाः ऐक्यात् अस्ति। तर्हि अस्ति चेत् तीरपदार्थनिष्ठाया विशेष्यता सा किं भवति? गङ्गापदजन्यबोधविषयत्वनिष्ठप्रकारता निरूपिता भवति। तदेव उक्तं प्रकृते। गङ्गादिपदजन्यबोधविषयत्वप्रकारता नाम बोधविषयत्वनिष्ठप्रकारता निरूपितत्वेपि कस्याः? तीरादिनिष्ठविशेष्यतायाः एतन्निरूपितत्वेपि न तस्याः तादृशविषयतात्वेन तादृशप्रकारता निरूपितत्वम् अपि तु शुद्धविषयतात्वेनेति नातिप्रसङ्गः नवालक्षणोच्छेदः इति। नाम किमस्ति तत्र? केवलं शुद्धविषयतात्वावच्छिन्न विषयत्वनिष्ठप्रकारता निरूपितत्वम् अस्ति। नाम गङ्गापदजन्यबोधविषयत्वनिष्ठ शुद्धविषयतात्वावच्छिन्नप्रकारता निरूपितत्वं तीरपदार्थनिष्ठविशेषतायां यद्यपि स्यात् तथापि गङ्गापदजन्यबोधविषयतात्वावच्छिन्न प्रकारता निरूपितत्वं तु न भवति। तत्तु केवले प्रवाहे एव भवति। एवमेव घटपदजन्यबोधविषयतात्वावच्छिन्न प्रकारता निरूपिता विशेषता पटे नास्ति। शुद्धविषयतात्वावच्छिन्न प्रकारता निरूपित विशेषता पटे स्यान्नाम इति कृत्वा घटपदात् पटस्य बोधापत्तिर्वा लक्षणा मात्रोच्छेद प्रसंगो वा न भवितुम् अर्हति इति उच्यते।